दिव्या जया तदमित जगत तम सगतिया निशेष देवगणा शक्ति समूह मूर्तिया तामम्बिकमखिलदेव महर्षि पूज्या भगत्या न तस्मविदधातु सुभागी सनः। यस्या प्रभावमतुलं भगवान् ब्रह्मा हरस्य न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशायत शुभभयसमतिकरत। देवी प्रवर्तन्ति हरि प्रसीदा प्रसीद मात जगत्खिलस्य प्रसीद विश्वेश्वरि पाहि विश्व त्वमेश्वरी देवी चराचरस्य। रोगानशेषान्नपहन्ति तुष्टा तुष्टा तु कामानं सकलानभीष्टान् त्वामाश्रितानं न विपन्नराणां त्वामाश्रिताः यस्त्वया प्रयन्ति। ॐ दुर्गे स्मृतहरसि भीतिमशेषदन्त स्वस्ति श्रुतातमतिमतिवशुभरसासि दारिद्र्यदुःखभयहरिणी त्वदन्या सर्वोपकारकरणाय सदा रचिताम्। त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सन्मयी तदेवी समस्तमितत् त्वं वै प्रसन्नाः भुवि मुक्तिहेतु। रक्ष्यांसि यत्रङ्ग्रविष्टा च नागा यत्रारसदस्सु बलानि यत्र दावानल यत्रं तथाब्धिमध्ये तत्र स्थितान्तो परिपासि विश्वम्। विद्यासु शास्त्रेषु विवेकदीपे स्पदसु वाक्यसु च कद्वदन्या मम दुगर्ते तिमहन्धकारे बिभ्रामयोत्यं तदतीव विश्वम्। सर्वबाधा विनिर्मुक्तं धनधान्यसनान्यतः मनुष्यमतप्रासिदेन भविष्यतेन संशयः। सृष्टिस्थितिविनाशना शक्तिभूत सनातनी गुणाश्रयि गुणमयी नारायणी नमस्तुते। सर्वबाधा प्रशमना त्रैलोक्य साक्षिणेश्वरी एवमेवं त्वयं कार्य मस्पद वैरिविनाशना। पत्नी मनोरमा देहि मनोव्रतानुसारिणं तारिणी दुर्ग संसार सागरस्य कुलभवाम्। देहि सौभाग्यमारोग्य देहि मे परम सुख रूपं देहि जयं देहि जसं देहि दिशं जहि। सर्वस्वरूपणे सर्वसे सर्वशक्ति समन्यते भयेभ्यस्ताहिनं देवी दुर्गे देवी नमस्तुते। शरणागतदीनार्त परित्राणं परायणे सर्वस्यार्ति हरिदेवी नारायणी नमस्तुते। नास्ति दैत्यं तेजासि स्वर्णिका सूर्यजा जगः सा घण्टा पातनं देवी पापेभ्यो नं सुदानि च। सन्ति कर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु च ग्रासो महात्मशृणुयान् मम। उपसर्गाः समं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्ननर्विदृष्टं सस्वप्नमुपजायते। रणाङ्गतः दिनार्थ परित्राणपरायणे। सर्वस्यास्ति हरिदेवी नारायणी नमस्तुते।